श्रीमन्नारायणमावाहयामि। ओम नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात्। पूर्वदिग्भागे पादुकाद्वयं संस्थाप्य तस्मिन् आदिशेषमावाहयामि। ओम आदिशेषाय नमः। इति आदिशेषमावाह्य आदिशेषाय विद्महे विष्णुतत्त्वाय धीमहि तन्नो शेषः प्रचोदयात्। आग्नेयदिग्भागे राजदण्डं संस्थाप्य तस्मिन् विश्वक्सेनमावाहयामि। ओम श्री विश्वक्सेनाय नमः। इति विश्वक्सेनमावाह्य ओम विश्वक्सेनाय विद्महे वेत्रहस्ताय धीमहि तन्नः शान्तः प्रचोदयात्। दक्षिणदिग्भागे राजमुद्रिकां संस्थाप्य तस्मिन् श्रीमहालक्ष्मीमावाहयामि। ओम श्रीं श्रियै नमः। इति महालक्ष्मीमावाह्य ओम महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मीः प्रचोदयात्। नैऋतिदिग्भागे हारद्वयं संस्थाप्य तस्मिन् भूदेवीम् एवं नीलादेवीं च आवाह्य ओम भूं भूम्यै नमः। ॐ नीं नीलायै नमः। इति भू नीलादेव्यौ आवाह्य ॐ धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात्। महादेव्यै च विद्महे श्रीभूसख्यै च धीमहि तन्नो नीला प्रचोदयात्। पश्चिमदिग्भागे चामरद्वयं संस्थाप्य तस्मिन् वैनतेयमावाहयामि। ओम गं गरुडाय नमः। इति गरुडमावाह्य ओम तत्पुरुषाय विद्महे सुवर्णपक्षाय धीमहि तन्नो गरुडः प्रचोदयात्। ततः वायव्यदिग्भागे छत्रं संस्थाप्य तस्मिन् अनन्तमावाहयामि। ओम अनन्ताय नमः। इति अनन्तमावाह्य ततः उत्तरदिग्भागे राजखड्गं संस्थाप्य तस्मिन् श्रीसुदर्शनमावाहयामि। ओम नयश्चक्राय विद्महे सहस्रज्वालाय धीमहि तन्नश्चक्रः प्रचोदयात्। ऐशान्यदिग्भागे मुक्ताहाराणि संस्थाप्य तस्मिन् चन्द्रमावाहयामि। ओम चं चन्द्राय नमः। इति चन्द्रमावाह्य ओमाप्यायस्व स्वसमेतुते विश्वतस्वमवृष्टियम् भवावायस्य सङ्गधे। अत्र आवाहित मण्डलत्रयाधिष्ठान देवताभ्यो नमः। ध्यानादि सकलोपचारान् समर्पयामि। अर्घ्यं समर्पयामि। पादयोः पाद्यं समर्पयामि। मुखे आचमनीयं समर्पयामि। औपचारिकेन स्नानं समर्पयामि। ओम आपोहिष्ठामयो भवस्तानम् ऊर्जे दधातना महेरणाय चक्षसे यो वः शिवतमोरधस्तस्य भाजयते हनः कुशलेरिव मातरः तस्मारङ्गनामो यस्य क्षयाय जिह्नः आपो जनयथा जनः। स्नानानन्तरं शुद्धाचमनीयं समर्पयामि। वस्त्रयुग्मं समर्पयामि। उत्तरीयं समर्पयामि। ऊर्ध्वपुण्ड्रान् धारयामि। यज्ञोपवीतं समर्पयामि। दिव्यश्रीचन्दनं समर्पयामि। पुष्पाणि समर्पयामि। धूपमाघ्रापयामि। हामनन्ताजकालाग्निरूपाक जगद्धूम सुगन्धिने सर्वगन्धवाहाय नमः स्वाहा। धूपमाघ्रापयामि। दीपं सन्दर्शयामि। ओम उद्दीप्य स्मजातवेदो भद्रन्निरुगुं नमः पशुगुष्ठमह्यमादमयेवनं च दिशो दश। भद्राद्रिराम गोविन्द वैकुण्ठ राम गोविन्द धूपदीपानन्तरं शुद्धाचमनीयं समर्पयामि। फलनैवेद्यं समर्पयामि। प्रोक्ष्य परिशिच्य निवेद्य ओम देवस्य त्वा सवितः प्रसवे बाहुभ्यां हस्ताभ्यां निर्वपन् गृहाण स्वाहा। मध्ये मध्ये उदकपानीयं समर्पयामि। उत्तरापोषणं समर्पयामि। पादौ हस्तौ च प्रक्षालयामि।